लोकः समस्तजगतां परमस्य पुंसः शक्तिस्वरूपिणि शिवे करुणार्द्रचित्ते लोकस्य शोकशमनाय कृतावतारे श्रीशारदेस्तु शिवदे तव सुप्रभातम्। बाल्ये भवस्य तमसः परिहारयित्रे लीलामनुष्यवपुषेऽथ गदाधराय दत्ते तदर्पितधियाप्तसमस्तविद्ये श्रीशारदेस्तु शुभदे तव सुप्रभातम्। बाल्यात् परे वयसि भर्तरि सम्प्रवृत्ताम् उन्मत्त इत्यनुचिताम् अवधूय वार्ताम् तद्दर्शनक्रमितदुर्गमदूरमार्गे श्रीरामकृष्णदयिते तव सुप्रभातम्। सन्न्यासिनम् पतिमवेक्ष्य च नोद्विजाने सेवार्पितत्रिकरणे परिशुद्धचित्ते तत्साधनाचरमसीम् निसमर्पिताङ्घ्रे श्रीरामकृष्णदयिते तव सुप्रभातम्। यामेव चात्मजननीम् भवतारिणीम् च सेवापरान्तु बुबुधे गुरुरस्तभेदः तस्या समस्तजगतोऽस्य शरण्यमूर्ते श्रीरामकृष्णदयिते तव सुप्रभातम्। आवृण्वती परमिकाम् प्रकृतिम् स्वकीयाम् संसारिणीव बहुदुःखजले भवाब्धौ सर्वं सहेश्रितजनोद्धरणैकदीक्षे श्रीरामकृष्णदयिते तव सुप्रभातम्। गेहस्य मार्जनविधौ मम कर्म शान्तिम् नायात्यसङ्खकरणैः क्रियमाणमेवम् आकस्मिकोक्तिविवृताखिलशक्तिरूपे श्रीरामकृष्ण परमेश्वरि सुप्रभातम्। श्रीरामकृष्णदयिते तदधीनसत्त्वे तद्भक्तवृन्दपरिपालिनि मुक्तिदात्रे तद्भावरक्तहृदये तदभिन्नतत्त्वे मातः समस्तजगताम् तव सुप्रभातम्। श्रीरामकृष्णदयिते तव सुप्रभातम्। श्रीशारदेस्तु शिवदे तव सुप्रभातम्।